श्री गुरुभ्यो नमः परम गुरुभ्यो नमः श्रीमदानंदतीर्थ भगवत्पादाचार्येभ्यो नमः हरि ओम। योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते अग्निर्वा अपामायतनम् आयतनवान् भवते यो अग्नेरायतनं वेद आयतनवान् भवते अपो वा अग्नेरायतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वा अपामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते अपो वै वायोरायतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते असो वै तपन्नवा आयतनम् आयतनवान् भवते योमुष्यतपत आयतनं वेद आयतनवान् भवते अपो वा अमुष्यतपत आयतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते चन्द्रमा वा अपामायतनम् आयतनवान् भवते यश्चन्द्रमस आयतनं वेद आयतनवान् भवते अपो वै चन्द्रमस आयतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते नक्षत्राणि वा आयतनम् आयतनवान् भवते यो नक्षत्राणि आयतनं वेद आयतनवान् भवते अपो वै नक्षत्राणि आयतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते पर्जन्यो वा अपामायतनम् आयतनवान् भवते यः पर्जन्यस्य आयतनं वेद आयतनवान् भवते अपो वै पर्जन्यस्य आयतनम् आयतनवान् भवते य एवं वेद योपामायतनं वेद आयतनवान् भवते संवत्सरो वा अपामायतनम् आयतनवान् भवते यः संवत्सरस्य आयतनं वेद आयतनवान् भवते अपो वै संवत्सरस्य आयतनम् आयतनवान् भवते य एवं वेद योऽप्सुनावं प्रतिष्ठतं वेद प्रत्येव तिष्ठति।